अरविरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यां मुदयविधिमुद्दिश्य दयया सनादाभ्यां जज्ञे जनकजननी मज्जगदिदं गगैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः समीरे यच्छाया चूरणशबलं चन्द्रशकलं धनुषौ नासीरं किमति न निबध्नाति दिशनां तनोतुद्भान्तं न दुरितदलितेन्द्रियकरमणं गणस्यैकश्चक्षं शिखुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धं सुमनसो वसन्त्यस्मिन् मन्ये फलमदनवाटी विटपिनां तनोतु क्षेमं न सर्वगण सौन्दर्यलहरी परिवाह स्तोता सरणिर्वसीमन्तसरणि वहन्ति सिन्दूरं प्रबलकमलीकारतिविरा विषामृन्दैर्बन्धि कृतमिव नवीनार्ककिरणम् आरालै स्वाभाव्यात् हरिकलवसश्रीविरलकैः परितं ते वक्त्रं परिहसनिमं चेर्वरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मरदहनचक्षुर्मधुरिः ललाटं लावण्या द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यसन्न्यासात् उभयमपि सम्भूय जनितः सुधारे पश्योति परिणमति